अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् आपातालनभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पुण्येन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जपेत् ध्यायेदीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डम् व्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाक्रपर्दा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालाः सुललितवपुषः शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकटितविभवान् प्रयच्छन्तु सौख्यम् श्यं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविडं च मे यन्त्रा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीलं च मे लयश्च मरुतं च मे ऋतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शैलं च मे शूद्रा च मे सुदिनं च मे ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभुजोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादयिषुः शिवतमा शिवम् बभूवते धनुः शिवा शरण्या यातवतया नो रुद्रमुरया याते रुद्रशिवा तवोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाम् गिरित्रताम् कुरु माहिंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगदयक्ष्मम् सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीभिश्च सर्वान् जम्भयन् सर्वाश्च यातुधान्यः असंयस्ताम्रो अरुणबुधबभ्रुः मङ्गलः ये चेमागुम् रुद्रा अवितो दिक्षु स्थिताः सहस्रशो वैशाखुम् खेडयीमहे असंयो वसर्पति नीलग्रीवो विरोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय भीरुषे अथो ये अस्य सत्त्वालोकम् तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोर्जाम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वम् सहस्राक्षशतेषु ते निशीर्य शिल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुप्रपद्यिनो विशल्यो बाणवाग्भुता अनेशन्नस्येषव आभुरस्य निषङ्गधिः याते हेतिर्मीढुष्ट्रमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे
उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनोऽधेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेषितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवश्च हेत्यै जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूताय हंसाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्मृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सर्पाणां पतये नमः। नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्नायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुकाविभ्यो जिभागुंसभ्यो मुष्णतां पतये नमो नमो सिमभ्यो रक्तं चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वाविभ्यश्च भो नमो नमः आतन्वारेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छभ्यो विसृजभ्यश्च भो नमो नमोऽस्यभ्यो विद्यभ्यश्च भो नमो नमः आशीनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठभ्यो धावभ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च भो नमः। नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च भो नमो नमः उगणाभ्यस्त्रिंहतेभ्यश्च भो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो भाभ्यः क्षुल्लकेभ्यश्च भो नमो नमो रथिभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यश्चेनानिभ्यश्च भो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च भो नमो नमः पुङ्गिष्टेभ्यो निषादेभ्यश्च भो नमो नमः ऋतुभ्यो दन्भकृभ्यश्च भो नमो नमो मृगयभ्यः स्वनिभ्यश्च भो नमो नमः स्वभ्यः स्वपतिभ्यश्च भो नमः। नमो भवाय च रुद्राय च नमः మన రాష్ట్రమే కాకుండా మన ఊళ్ళో కూడా అన్ని ప్రాంతాల శివాలయాలు అంతా కూడా భక్తులంతా కూడా వాళ్ళ కుటుంబాలు వాళ్ళు చేసే వృత్తుల్లో ముందుకెళ్ళాలని ఈరోజు అనేక ప్రాంతాలు